నమో కాలభైరవాయ నమః. స్వర్ణాకర్షణ భైరవ స్తోత్రం. ఈ స్వర్ణాకర్షణ భైరవ స్తోత్రం అనేది శివుని ఉగ్రరూపమైన భైరవుడిని యొక్క చాలా ప్రసిద్ధ స్తోత్రం. స్వర్ణాకర్షణ భైరవ స్తోత్రం అంటే బంగారాన్ని ఆకర్షించే భైరవ స్తోత్రం అని అర్థం. భైరవుడు శివుని యొక్క ఉగ్రరూపం మరియు కాశీ నగరం యొక్క క్షేత్రపాలకుడు. స్వర్ణాకర్షణ భైరవుడు ఆహ్లాదకరమైన రూపాన్ని కలిగి ఉంటాడు. అయితే ఈ స్వర్ణాకర్షణ భైరవ స్తోత్రాన్ని ఎవరైతే నిత్యం పఠిస్తారో వారికి స్వామి రక్షణ కవచంలా ఉండి రక్షిస్తారు. దుష్ట శక్తుల నుండి, గ్రహ పీడల నుండి, శత్రువుల బారి నుండి రక్షిస్తారు. అంతేకాకుండా నిత్యం భక్తితో ఎవరైతే పఠిస్తారో వారికి కష్టాలు అనేవి దరిచేరవు. ఇప్పటిదాకా పడ్డ ఇబ్బందులు తొలగి ప్రతి పనిలోనూ విజయం చేకూరేలా ముందు అడుగు పడుతుంది. నమ్మకంతో, నిష్ఠతో, భక్తి శ్రద్ధలతో ఈ స్తోత్రాన్ని పఠించండి. ఓం అస్య శ్రీ స్వర్ణాకర్షణ భైరవ స్తోత్ర మహామంత్రస్య బ్రహ్మర్షిః అనుష్టుప్ ఛందః శ్రీ స్వర్ణాకర్షణ భైరవో దేవతా హ్రీం బీజం క్లీం శక్తిః సహ కీలకం మమ దారిద్ర్యనాశార్థే పాఠే వినియోగః. పారిజాతద్రుమకాంతారే స్థితే మాణిక్యమండపే సింహాసనగతం వందే భైరవం స్వర్ణదాయకం. గాంగేయపాత్రం డమరుం త్రిశూలం వరం కరః సందదంతం త్రినేత్రం దివ్యాయుతం తప్త స్వర్ణవర్ణ స్వర్ణాకర్షణ భైరవమాశ్రయామి. ఓం ఐం హ్రీం శ్రీం ఐం శ్రీం అపదుద్ధారణాయ హ్రం హ్రీం హ్రుం అజామలవధ్యాయ లోకేశ్వరాయ స్వర్ణాకర్షణ భైరవాయ మమ దారిద్ర్య విద్వేషణాయ మహాభైరవాయ నమః. శ్రీం హ్రీం ఐం. ఓం నమస్తే భైరవాయ బ్రహ్మ విష్ణు శివాత్మనే నమః త్రైలోక్యవంద్యాయ వరదాయ వరాత్మనే రత్నసింహాసనస్థాయ దివ్యాభరణశోభినే దివ్యమాల్యా విభూషాయ నమస్తే దివ్యమూర్తయే. నమస్తే అనేకహస్తాయ అనేకశిరసే నమః. నమస్తే అనేకనేత్రాయ అనేకవిభవే నమః. నమస్తే అనేకకంఠాయ అనేకాంశాయ తే నమః. నమస్తే అనేకపార్శ్వాయ నమస్తే దివ్యతేజసే. అనేకాయుధయుక్తాయ అనేకాసురసేవినే అనేకగుణయుక్తాయ మహాదేవాయ తే నమః. నమో దారిద్ర్యకాలాయ మహాసంపత్ప్రదాయినే శ్రీభైరవీ సంయుక్తాయ త్రిలోకేశాయ తే నమః. దిగంబర నమస్తుభ్యం దివ్యంగాయ నమో నమః. నమోస్తు దైత్యకాలాయ పాపకాలాయ తే నమః. సర్వజ్ఞాయ నమస్తుభ్యం నమస్తే దివ్యచక్షుషే. అజితాయ నమస్తుభ్యం జితమిత్రాయ తే నమః. నమస్తే రుద్రరూపాయ మహావీరాయ తే నమః. నమోస్త్వానంతవీర్యాయ महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तानां शान्तिदायिने। गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषिता कामयाति नमः। दीर्घमायास्वरूपाय महामायाय ते नमः। सृष्टिमायास्वरूपाय निसर्गासमयाय ते। सुरलोकसुपूज्याय अपदुद्धारणाय च। नमो नमो भैरवाय महादारिद्र्यनाशिने। उन्मूलने कर्मटाय अलक्ष्म्यः सर्वदा नमः। नमो अजामलवद्याय नमो लोकेश्वराय ते। स्वर्णाकर्षणशीलाय भैरवाय नमो नमः। मम दारिद्र्यविद्वेषणाय लक्षाय ते नमः। नमो लोकत्रयेशाय स्वानन्दनिहिताय ते। नमः श्रीबीजरूपाय सर्वकामप्रदायिने। नमो महाभैरवाय श्री भैरवा नमो नमः। धनाध्यक्षा नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय आदिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते मन्त्ररूपिणे। नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे। नमो देवाय गुह्याय प्रचलाय नमो नमः। नमस्ते बालरूपाय परेषां बलनाशिने। नमस्ते स्वर्णसंस्थाय नमो भूतलवासिने। नमः पातालवासाय अनाधाराय ते नमः। नमो नमस्ते शान्ताय अनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रया सुशोभिने। नमो णिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रा प्रतीकाश वदनाम्भोजशोभिने। नमस्तेऽस्तु स्वरूपाय स्वर्णालङ्कारशोभिने। नमः स्वर्णाकर्षणाय स्वर्णाभाय नमो नमः। नमस्ते स्वर्णकण्ठाय स्वर्णाभा अम्बरधारिणे। स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपादाय स्वर्णकाञ्चीशुशोभिने। नमस्ते स्वर्णजङ्घाय भक्तकामादुधात्मने। नमस्ते स्वर्णभक्ताय कल्पवृक्षास्वरूपिणे। चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने। कल्पद्रुमाद्यः संस्थाय बहुस्वर्णाप्रदायिने। नमो हेमाकर्षणाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव। पश्य मां करुणादृष्ट्या शरणागतवत्सला। श्रीमहाभैरवस्य इदं स्तोत्रमुक्तं सुदुर्लभम्। मन्त्रात्मकं महापुण्यं सर्वैश्वर्यप्रदायकम्। यः पठे नित्यम् एकाग्रं पातकैः सा प्रमुच्यते। लभते महतीं लक्ष्मीम् अष्टैश्वर्यम् अवाप्नुयात्। चिन्तामणिम् अवाप्नोति धेनुकल्पातरुं ध्रुवम्। स्वर्णराशिम् अवाप्नोति शीघ्रमेव न संशयः। त्रिसन्ध्यं यः पठे नित्यं दशावृत्त्या नरोत्तमः। स्वप्ने श्रीभैरवः तस्य साक्षात् भूत्वा जगद्गुरुः। स्वर्णराशि ददात्यस्यै तत्क्षणं नात्र संशयः। अष्टावृत्त्या पठेत्यस्तु सन्ध्यायां वा नरोत्तमाम्। लभते सकलान् कामान् सप्ताहान्नात्र संशयः। सर्वदा यः पठेत् स्तोत्रं भैरवस्य महात्मनः। लोकत्रयं वशीकुर्यात् अचलां लक्ष्मीम् अवाप्नुयात्। न भयं विद्यते क्वापि विषभूतादिसम्भवम्। म्रियते शत्रवः तस्य अलक्ष्मीनाशम् अवाप्नुयात्। अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः। अष्टपञ्चत्वर्णाढ्यो मन्त्रराजः प्रकीर्तितः। दारिद्र्यदुःखशमनः स्वर्णाकर्षणकारकः। या येन सञ्चयेत् धीमान् स्तोत्रं वा प्रपठेत् सदा। महाभैरवसायुज्यं सा अनन्तकाले लभेत् ध्रुवम्। इति रुद्रयमालतन्त्रे స్వర్ణాకర్షణ భైరవ స్తోత్రం సంపూర్ణం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.